प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ चान्द्री नमः। ॐ दाक्षायण्यै नमः। ॐ शिखायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ वेलायै नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ परायै नमः। ॐ कालिकायै नमः। ॐ पञ्चिकायै नमः। ॐ वाग्मिन्यै नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानायै नमः। ॐ वेदगर्भायै नमः। ॐ अम्बिकायै नमः। ॐ धृत्यै नमः। ॐ सङ्ख्यायै नमः। ॐ जातये नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मक्ष्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्ररूपिण्यै नमः। ॐ गायत्री नमः। ॐ सोमसम्भूत्यै नमः। ॐ सावित्र्यै नमः। ॐ प्रणवात्मिकायै नमः। ॐ शाङ्कर्यै नमः। ॐ वैष्णव्यै नमः। ॐ ब्राह्म्यै नमः। ॐ सर्वदेवनमस्कृतायै नमः। ॐ दुर्गायै नमः। ॐ सेव्यायै नमः। ॐ कुबेराक्ष्यै नमः। ॐ करवीरनिवासिन्यै नमः। ॐ जयायै नमः। ॐ विजयायै नमः। ॐ जयन्त्यै नमः। ॐ अपराजितायै नमः। ॐ कुब्जिकायै नमः। ॐ कालिकायै नमः। ॐ शास्त्र्यै नमः। ॐ वीणापुस्तकधारिण्यै नमः। ॐ सर्वज्ञशक्तये नमः। ॐ श्रीशक्तये नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ इडापिङ्गलिकामध्यमृणालीतन्तुरूपिण्यै नमः। ॐ यज्ञेशान्यै नमः। ॐ प्रथायै नमः। ॐ दीक्षायै नमः। ॐ दक्षिणायै नमः। ॐ सर्वमोहिन्यै नमः। ॐ अष्टाङ्गयोगिन्यै नमः। ॐ देव्यै नमः। ॐ निर्बीजध्यानगोचरायै नमः। ॐ सर्वतीर्थस्थितायै नमः। ॐ शुद्धायै नमः। ॐ सर्वपर्वतवासिन्यै नमः। ॐ वेदशास्त्रप्रमाणायै नमः। ॐ देव्यै नमः। ॐ षडङ्गादिपदक्रमायै नमः। ॐ शिवायै नमः। ॐ धात्र्यै नमः। ॐ शुभानन्दायै नमः। ॐ यज्ञकर्मस्वरूपिण्यै नमः। ॐ व्रतिन्यै नमः। ॐ मेनकायै नमः। ॐ देव्यै नमः। ॐ ब्रह्माण्यै नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ एकाक्षरपरायै नमः। ॐ तारायै नमः। ॐ भवबन्धविनाशिन्यै नमः। ॐ विश्वम्भरायै नमः। ॐ धराधारायै नमः। ॐ निराधारायै नमः। ॐ अधिकस्वरायै नमः। ॐ राकायै नमः। ॐ कुक्ष्वे नमः। ॐ अमावास्यायै नमः। ॐ पूर्णिमायै नमः। ॐ अनुमत्यै नमः। ॐ द्युतये नमः। ॐ शिनीवायै नमः। ॐ शिवायै नमः। ॐ अवश्यायै नमः। ॐ वैश्वदेव्यै नमः। ॐ पिशङ्गिला। कालायै नमः। ॐ पिप्पलायै नमः। ॐ विशालाक्ष्यै नमः। ॐ रक्षोघ्नै नमः। ॐ वृष्टिकारिण्यै नमः। ॐ दुष्टविद्राविण्यै नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ शारदायै नमः। ॐ शरसन्धानायै नमः। ॐ सर्वशस्त्रस्वरूपिण्यै नमः। ॐ युद्धमध्यस्थितायै नमः। ॐ देव्यै नमः। ॐ सर्वभूतप्रभञ्जन्यै नमः। ॐ अयुद्धायै नमः। ॐ युद्धरूपायै नमः। ॐ शान्तायै नमः। ॐ शान्तिस्वरूपिण्यै नमः। ॐ गङ्गायै नमः। ॐ सरस्वती वेणी यमुना नर्मदापगायै नमः। ॐ समुद्रवसनावासायै नमः। ॐ ब्रह्माण्डश्रेणिमेखलायै नमः। ॐ पञ्चवक्त्रायै नमः। ॐ दशभुजायै नमः। ॐ शुद्धस्फटिकसन्निभायै नमः। ॐ रक्तायै नमः। ॐ कृष्णायै नमः। ॐ सीतायै नमः। ॐ पीतायै नमः। ॐ सर्ववर्णायै नमः। ॐ निरीश्वर्यै नमः। ॐ कालिकायै नमः। ॐ चक्रिकायै नमः। ॐ देव्यै नमः। ॐ सत्यायै नमः। ॐ वटुकास्थितायै नमः। ॐ तरुण्यै नमः। ॐ वारुण्यै नमः। ॐ नार्यै नमः। ॐ ज्येष्ठादेव्यै नमः। ॐ सुरेश्वर्यै नमः। ॐ विश्वम्भरधरायै नमः। ॐ कर्त्र्यै नमः। ॐ गणार्गलविभञ्जिन्यै नमः। ॐ सन्ध्यारात्रिदिवाज्योत्स्नायै नमः। ॐ कलाकाष्ठायै नमः। ॐ निमेषिकायै नमः। ॐ उर्व्यै नमः। ॐ कात्यायिन्यै नमः। ॐ शुभ्रायै नमः। ॐ संसारार्णवतारिण्यै नमः। ॐ कपिलायै नमः। ॐ कीलिकायै नमः। ॐ अशोकायै नमः। ॐ मल्लिका नवमल्लिकायै नमः। ॐ देविकायै नमः। ॐ नन्दिकायै नमः। ॐ शान्तायै नमः। ॐ भञ्जिकायै नमः। ॐ भयभञ्जिकायै नमः। ॐ कौशिक्यै नमः। ॐ वैदिक्यै नमः। ॐ देव्यै नमः। ॐ शौर्यै नमः। ॐ रूपाधिकायै नमः। ॐ अतिभाषे नमः। ॐ दिग्वस्त्रायै नमः। ॐ नववस्त्रायै नमः। ॐ कन्यकायै नमः। ॐ कमलोद्भवायै नमः। ॐ श्रियै नमः। ॐ सौम्यलक्षणायै नमः। ॐ अतीतदुर्गायै नमः। ॐ सूत्रप्रबोधिकायै नमः। ॐ श्रद्धायै नमः। ॐ मेधायै नमः। ॐ कृतायै नमः। ॐ प्रज्ञायै नमः। ॐ धारणायै नमः। ॐ कान्त्यै नमः। ॐ श्रुतये नमः। ॐ स्मृतये नमः। ॐ धृतये नमः। ॐ धन्यायै नमः। ॐ भूतये नमः। ॐ इष्ट्यै नमः। ॐ मनीषिण्यै नमः। ॐ विरक्तये नमः। ॐ व्यापिन्यै नमः। ॐ मायायै नमः। ॐ सर्वमायाप्रभञ्जन्यै नमः। ॐ माहेन्द्रै नमः। ॐ मन्त्रिण्यै नमः। ॐ सिंह्यै नमः। ॐ इन्द्रजालस्वरूपिण्यै नमः। ॐ अवस्थात्रयनिर्मुक्तायै नमः। ॐ गुणत्रयविवर्जितायै नमः। ॐ ईशनत्रयनिर्मुक्तायै नमः। ॐ सर्वरोगविवर्जितायै नमः। ॐ योगिध्यानान्तगम्यायै नमः। ॐ योगध्यानपरायणायै नमः। ॐ त्रयीशिखविशेषज्ञायै नमः। ॐ वेदान्तज्ञानरूपिण्यै नमः। ॐ भारत्यै नमः। ॐ कमलायै नमः। ॐ भाषायै नमः। ॐ पद्मा पद्मवत्यै नमः। ॐ कृतये नमः। ॐ गौतम्यै नमः। ॐ गोमत्यै नमः। ॐ गौर्यै नमः। ॐ ईशानायै नमः। ॐ हंसवाहिन्यै नमः। ॐ नारायण्यै नमः। ॐ प्रभाधारायै नमः। ॐ जाह्नव्यै नमः। ॐ शङ्करात्मज्ञायै नमः। ॐ चित्रघण्टायै नमः। ॐ सुनन्दायै नमः। ॐ श्रियै नमः। ॐ मानव्यै नमः। ॐ मनुसम्भवायै नमः। ॐ स्तम्भिन्यै नमः। ॐ क्षोभिण्यै नमः। ॐ मार्च्यै नमः। ॐ भ्रामिण्यै नमः। ॐ शत्रुमारिण्यै नमः। ॐ मोहिन्यै नमः। ॐ द्वेषिण्यै नमः। ॐ वीरायै नमः। ॐ अघोरायै नमः। ॐ रुद्ररूपिण्यै नमः। ॐ रुद्रैकादशिन्यै नमः। ॐ पुण्यायै नमः। ॐ कल्याण्यै नमः। ॐ लाभकारिण्यै नमः। ॐ देवदुर्गायै नमः। ॐ महादुर्गायै नमः। ॐ स्वप्नदुर्गायै नमः। ॐ अष्टभैरव्यै नमः। ॐ सूर्यचन्द्राग्निरूपायै नमः। ॐ ग्रहनक्षत्ररूपिण्यै नमः। ॐ बिन्दुनादकलातीतायै नमः। ॐ बिन्दुनादकलात्मिकायै नमः। ॐ दशवायुजयाकारायै नमः। ॐ कलाषोडशसंयुतायै नमः। ॐ काश्यप्यै नमः। ॐ कमलायै नमः। ॐ देव्यै नमः। ॐ नादचक्रनिवासिन्यै नमः। ॐ ऋणाधारायै नमः। ॐ स्थिरायै नमः। ॐ गुह्यायै नमः। ॐ देविकायै नमः। ॐ चक्ररूपिण्यै नमः। ॐ अविद्यायै नमः। ॐ शार्वर्यै नमः। ॐ भुञ्जायै नमः। ॐ जम्भासुरनिबर्हिण्यै नमः। ॐ श्रीकायायै नमः। ॐ श्रीकलायै नमः। ॐ शुभ्रायै नमः। ॐ कर्मनिर्मूलकारिण्यै नमः। ॐ आदिलक्ष्म्यै नमः। ॐ गुणाधारायै नमः। ॐ पञ्चब्रह्मात्मिकायै नमः। ॐ परायै नमः। ॐ श्रुतये नमः। ॐ ब्रह्ममुखावासायै नमः। ॐ सर्वसम्पत्तिरूपिण्यै नमः। ॐ मृतसञ्जीविन्यै नमः। ॐ मैत्र्यै नमः। ॐ कामिन्यै नमः। ॐ कामवर्जितायै नमः। ॐ निर्वाणमार्गदायै नमः। ॐ देव्यै नमः। ॐ हंसिन्यै नमः। ॐ कालिकायै नमः। ॐ क्षमायै नमः। ॐ सपर्यायै नमः। ॐ गुणिन्यै नमः। ॐ भिन्नायै नमः। ॐ निर्गुणायै नमः। ॐ अखण्डितायै नमः। ॐ शुभायै नमः। ॐ स्वामिन्यै नमः। ॐ वेदिन्यै नमः। ॐ शक्यायै नमः। ॐ शाम्बर्यै नमः। ॐ चक्रधारिण्यै नमः। ॐ दण्डिन्यै नमः। ॐ मुण्डिन्यै नमः। ॐ व्याघ्रै नमः। ॐ शिखिन्यै नमः। ॐ सोमसंहतये नमः। ॐ चिन्तामणये नमः। ॐ चिदानन्दायै नमः। ॐ पञ्चबाणप्रबोधिन्यै नमः। ॐ बाणश्रेणये नमः। ॐ सहस्राक्ष्यै नमः। ॐ सहस्रभुजपादुकायै नमः। ॐ सन्ध्याबलये नमः। ॐ त्रिसन्ध्याख्यायै नमः। ॐ ब्रह्माण्डमणिभूषणायै नमः। ॐ वासव्यै नमः। ॐ वारुणीसेव्यायै नमः। ॐ कुलिकायै नमः। ॐ मन्त्ररञ्जिन्यै नमः। ॐ जितप्राणस्वरूपायै नमः। ॐ कान्तायै नमः। ॐ काम्यवरप्रदायै नमः। ॐ मन्त्रब्राह्मणविद्यार्थायै नमः। ॐ नादरूपायै नमः। ॐ हविष्मत्यै नमः। ॐ अथर्वण्यै नमः। ॐ श्रुत्यै नमः। ॐ शून्यायै नमः। ॐ कल्पनावर्जितायै नमः। ॐ सत्यै नमः। ॐ सत्ताजातये नमः। ॐ प्रमायै नमः। ॐ मेयायै नमः। ॐ अप्रमित्यै नमः। ॐ प्राणदायै नमः। ॐ गतये नमः। ॐ अपर्णायै नमः। ॐ पञ्चवर्णायै नमः। ॐ सर्वदायै नमः। ॐ भुवनेश्वर्यै नमः। ॐ त्रैलोक्यमोहिन्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभर्त्यै नमः। ॐ क्षरायै नमः। ॐ अक्षरायै नमः। ॐ हिरण्यवर्णायै नमः। ॐ हरिण्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ कैवल्यपदवीरेखायै नमः। ॐ सूर्यमण्डलसंस्थितायै नमः। ॐ सोममण्डलमध्यस्थायै नमः। ॐ वह्निमण्डलसंस्थितायै नमः। ॐ वायुमण्डलमध्यस्थायै नमः। ॐ व्योममण्डलसंस्थितायै नमः। ॐ चक्रिकायै नमः, ॐ चक्रमध्यस्थायै नमः, ॐ चक्रमार्गप्रवर्तिन्यै नमः, ॐ कोकिलाकुलचक्राशायै नमः, ॐ पक्षतये नमः, ॐ पङ्क्तिपावनायै नमः, ॐ सर्वसिद्धान्तमार्गस्थायै नमः, ॐ षड्वर्णावरवर्जितायै नमः, ॐ शतरुद्रहरायै नमः, ॐ हन्त्रे नमः, ॐ सर्वसंहारकारिण्यै नमः, ॐ पुरुषायै नमः, ॐ पौरुष्यै नमः, ॐ तुष्टये नमः, ॐ सर्वतन्त्रप्रसूतिकायै नमः, ॐ अर्धनारीश्वर्यै नमः, ॐ देव्यै नमः, ॐ सर्वविद्याप्रदायिन्यै नमः, ॐ भार्गव्यै नमः, ॐ याजुषी विद्यायै नमः, ॐ सर्वोपनिषदास्थितायै नमः, ॐ व्योमकेशाखिलप्राणायै नमः, ॐ पञ्चकोशविलक्षणायै नमः, ॐ पञ्चकोशात्मिकायै नमः, ॐ प्रतीचे नमः, ॐ पञ्चब्रह्मात्मिकायै नमः, ॐ शिवायै नमः, ॐ जगज्जराजनित्रै नमः, ॐ पञ्चकर्मप्रसूतिकायै नमः, ॐ वाग्देव्याभरणाकारायै नमः, ॐ सर्वकाम्यस्थितास्थितायै नमः, ॐ अष्टादशचतुष्षष्टिपीठिका विद्यायायुतायै नमः, ॐ कालिकाकर्षणश्यामायै नमः, ॐ यक्षिण्यै नमः, ॐ किन्नरेश्वर्यै नमः, ॐ केतक्यै नमः, ॐ मल्लिकायै नमः, ॐ अशोकायै नमः, ॐ वाराह्यै नमः, ॐ धरण्यै नमः, ॐ ध्रुवायै नमः, ॐ नारसिंहै नमः, ॐ महोग्रास्यायै नमः, ॐ भक्तानामार्तिनाशिन्यै नमः, ॐ अन्तर्बलायै नमः, ॐ स्थिरायै नमः, ॐ लक्ष्म्यै नमः, ॐ जरामरणनाशिन्यै नमः, ॐ श्रीरञ्जितायै नमः, ॐ श्रीमहाकायायै नमः, ॐ सोमसूर्याग्निलोचनायै नमः, ॐ अदितये नमः, ॐ देवमात्रे नमः, ॐ अष्टपुत्रायै नमः, ॐ अष्टयोगिन्यै नमः, ॐ अष्टप्रकृतये नमः, ॐ अष्टाष्टविभ्राजिन्यै नमः, ॐ विकृताकृतये नमः, ॐ दुर्भिक्षध्वंसिन्यै नमः, ॐ देव्यै नमः, ॐ सीतायै नमः, ॐ सत्यायै नमः, ॐ रुक्मिण्यै नमः, ॐ ख्यातियायै नमः, ॐ भार्गव्यै नमः, ॐ देव्यै नमः, ॐ देवयोनये नमः, ॐ तपस्विन्यै नमः, ॐ शाकम्भर्यै नमः, ॐ महाशोणायै नमः, ॐ गरुडोपरि संस्थितायै नमः, ॐ सिंहगायै नमः, ॐ व्याघ्रगायै नमः, ॐ देव्यै नमः, ॐ वायुगायै नमः, ॐ महाद्रिगायै नमः, ॐ अकारादिक्षकारान्तायै नमः, ॐ सर्वविद्याधिदेवतायै नमः, ॐ मन्त्रव्याख्याननिपुणायै नमः, ॐ ज्योतिःशास्त्रैकलोचनायै नमः, ॐ इडापिङ्गलिकामध्यसुषुम्नायै नमः, ॐ ग्रन्थिभेदिन्यै नमः, ॐ कालचक्राश्रयोपेतायै नमः, ॐ कालचक्रस्वरूपिण्यै नमः, ॐ वैशारद्यै नमः, ॐ अतिश्रेष्ठायै नमः, ॐ वरिष्ठायै नमः, ॐ सर्पदीपिकायै नमः, ॐ वैनायक्यै नमः, ॐ वरारोहायै नमः, ॐ श्रोणीवेलायै नमः, ॐ बहिर्वलये नमः, ॐ जम्भिन्यै नमः, ॐ जृम्भिन्यै नमः, ॐ जृम्भकारिण्यै नमः, ॐ गणकारिकायै नमः, ॐ शरण्यै नमः, ॐ चक्रिकायै नमः, ॐ अनन्तायै नमः, ॐ सर्वव्याधिचिकित्सक्यै नमः, ॐ देवक्यै नमः, ॐ देवसङ्काशायै नमः, ॐ वारिधये नमः, ॐ करुणाकरायै नमः, ॐ शर्वर्यै नमः, ॐ सर्वसम्पन्नायै नमः, ॐ सर्वपापप्रभञ्जिन्यै नमः, ॐ एकमात्रायै नमः, ॐ द्विमात्रायै नमः। ॐ त्रिमात्रायै नमः। ॐ अर्धमात्रायै नमः। ॐ परायै नमः। ॐ सूक्ष्मायै नमः। ॐ सूक्ष्मार्ध अर्धपरायै नमः। ॐ अपरायै नमः। ॐ एकवीरायै नमः। ॐ विशेषाख्यायै नमः। ॐ षष्ठीदेव्यै नमः। ॐ मनस्विन्यै नमः। ॐ नैष्कर्म्यायै नमः। ॐ निष्कलालोकायै नमः। ॐ ज्ञानकर्माधिकायै नमः। ॐ गुणायै नमः। ॐ सबन्ध्वानन्दसन्दोहायै नमः। ॐ व्योमाकारायै नमः। ॐ निरूपितायै नमः। ॐ गद्यपद्यात्मिका वाण्यै नमः। ॐ सर्वालङ्कारसंयुतायै नमः। ॐ साधुबन्धपदन्यासायै नमः। ॐ सर्वौकसे नमः। ॐ घटिकावलये नमः। ॐ षट्कर्मण्ये नमः। ॐ कर्कशाकारायै नमः। ॐ सर्वकर्मविवर्जितायै नमः। ॐ आदित्यवर्णायै नमः। ॐ अपर्णायै नमः। ॐ कामिन्यै नमः। ॐ नररूपिण्यै नमः। ॐ ब्रह्माण्यै नमः। ॐ ब्रह्मसन्तानायै नमः। ॐ वेदवागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुतायै नमः। ॐ सद्यो वेदवत्यै नमः। ॐ सर्वायै नमः। ॐ हंस्यै नमः। ॐ विद्याधिदेवतायै नमः। ॐ विश्वेश्वर्यै नमः। ॐ जगद्धात्र्यै नमः। ॐ विश्वनिर्माणकारिण्यै नमः। ॐ वैदिक्यै नमः। ॐ वेदरूपायै नमः। ॐ कालिकायै नमः। ॐ कालरूपिण्यै नमः। ॐ नारायण्यै नमः। ॐ महादेव्यै नमः। ॐ सर्वतत्त्वप्रवर्तिन्यै नमः। ॐ हिरण्यवर्णरूपायै नमः। ॐ हिरण्यपदसम्भवायै नमः। ॐ कैवल्यपदव्यै नमः। ॐ पुण्यायै नमः। ॐ कैवल्यज्ञानलक्षितायै नमः। ॐ ब्रह्मसम्पत्तिरूपायै नमः। ॐ ब्रह्मसम्पत्तिकारिण्यै नमः। ॐ वारुण्यै नमः। ॐ वारुणाराध्यायै नमः। ॐ सर्वकर्मप्रवृत्तिन्यै नमः। ॐ एकाक्षरपरायुक्तायै नमः। ॐ सर्वदारिद्र्यभञ्जिन्यै नमः। ॐ पाशाङ्कुशान्वितायै नमः। ॐ दिव्यायै नमः। ॐ वीणाव्याख्याक्षसूत्रभृते नमः। ॐ एकमूर्तये नमः। ॐ त्रयीमूर्तये नमः। ॐ मधुकैटभभञ्जिन्यै नमः। ॐ साङ्ख्यायै नमः। ॐ साङ्ख्यवत्यै नमः। ॐ ज्वालायै नमः। ॐ ज्वलन्त्यै नमः। ॐ कामरूपिण्यै नमः। ॐ जागृत्यै नमः। ॐ सर्वसम्पत्तये नमः। ॐ सुषुप्तायै नमः। ॐ श्रेष्ठदायिन्यै नमः। ॐ कपालिन्यै नमः। ॐ महादंष्ट्रायै नमः। ॐ भ्रुकुटीकुटिलाननायै नमः। ॐ सर्वावासायै नमः। ॐ सुवासायै नमः। ॐ बृहत्यै नमः। ॐ सृष्ट्यै नमः। ॐ शक्वर्यै नमः। ॐ छन्दोगणप्रतिष्ठायै नमः। ॐ कल्माष्यै नमः। ॐ करुणात्मिकायै नमः। ॐ चक्षुष्मत्यै नमः। ॐ महाघोषायै नमः। ॐ खड्गचर्मधरायै नमः। ॐ अशन्यै नमः। ॐ शिल्पवैचित्र्यविद्योतितायै नमः। ॐ सर्वतोभद्रवासिन्यै नमः। ॐ अचिन्त्यलक्षणाकारायै नमः। ॐ सूत्रभाष्यनिबन्धनायै नमः। ॐ सर्ववेदार्थसम्पत्तये नमः। ॐ सर्वशास्त्रार्थमातृकायै नमः। ॐ अकारादिक्षकारान्त सर्ववर्णकृतस्थलायै नमः। ॐ सर्वलक्ष्म्यै नमः। ॐ सदानन्दायै नमः। ॐ सारविद्यायै नमः। ॐ सदाशिवायै नमः। ॐ सर्वज्ञानायै नमः। ॐ सर्वशक्त्यै नमः। ॐ खेचरीरूपकायै नमः। ॐ उच्छ्रितायै नमः। ॐ अणिमादिगुणोपेतायै नमः। ॐ पराकाष्ठायै नमः। ॐ परागतये नमः। ॐ हंसयुक्तविमानस्थायै नमः। ॐ हंसारूढशशिप्रभायै नमः। ॐ भवान्यै नमः। ॐ वासनाशक्तये नमः। ॐ आकृतिस्थायै नमः। ॐ अखिलायै नमः। ॐ तन्त्रहेतवे नमः। ॐ विचित्राङ्ग्यै नमः। ॐ व्योमगङ्गाविनोदिन्यै नमः। ॐ वर्षायै नमः। ॐ वार्षिकायै नमः, ॐ ऋग्यजुस्सामरूपिण्यै नमः, ॐ महानद्यै नमः, ॐ नदीपुण्यायै नमः, ॐ अगण्यपुण्यगणक्रियायै नमः, ॐ समाधिगतलभ्यार्थायै नमः, ॐ श्रोतव्यायै नमः, ॐ स्वप्रियायै नमः, ॐ घृणायै नमः, ॐ नामाक्षरपदायै नमः, ॐ देव्यै नमः, ॐ उपसर्गनखाञ्चितायै नमः, ॐ निपातोरुद्वय्यै नमः, ॐ जङ्घामातृकायै नमः, ॐ मन्त्ररूपिण्यै नमः, ॐ आशीनायै नमः, ॐ शयानायै नमः, ॐ तिष्ठन्त्यै नमः, ॐ धावनाधिकायै नमः, ॐ लक्ष्यलक्षणयोगाढ्यायै नमः, ॐ ताद्रूप्यगणनाकृतये नमः, ॐ एकरूपाय नमः, ॐ अनेकरूपायै नमः, ॐ इन्दुरूपायै नमः, ॐ सदाकृतये नमः, ॐ समासतद्धिताकारायै नमः, ॐ विभक्तिवचनात्मिकायै नमः, ॐ स्वाहाकारायै नमः, ॐ स्वधाकारायै नमः, ॐ श्रीप्रत्यर्थाङ्गनन्दिन्यै नमः, ॐ गम्भीरायै नमः, ॐ गहनायै नमः, ॐ गुह्यायै नमः, ॐ योनिलिङ्गार्थधारिण्यै नमः, ॐ शेषवासुकिसंसेव्यायै नमः, ॐ चपलायै नमः, ॐ वरवर्णिन्यै नमः, ॐ कारुण्याकारसम्पत्तये नमः, ॐ कीलकृते नमः, ॐ मन्त्रकीलिकायै नमः, ॐ शक्तिबीजात्मिकायै नमः, ॐ सर्वमन्त्रेष्ठायै नमः, ॐ अक्षयकामनायै नमः, ॐ आग्नेयिन्यै नमः, ॐ पार्थिवायै नमः, ॐ आप्यायै नमः, ॐ वायव्यायै नमः, ॐ व्योमकेतनायै नमः, ॐ सत्यज्ञानात्मिकायै नमः, ॐ नन्दायै नमः, ॐ ब्राह्म्यै नमः, ॐ ब्रह्माण्यै नमः, ॐ सनातन्यै नमः, ॐ अविद्यावासनामायायै नमः, ॐ प्रकृतये नमः, ॐ सर्वमोहिन्यै नमः, ॐ शक्तये नमः, ॐ धारणशक्तये नमः, ॐ चिद्रूपिण्यै नमः, ॐ चिच्छक्तये नमः, ॐ योगिन्यै नमः, ॐ वक्त्रारुणायै नमः, ॐ महामायायै नमः, ॐ मरीचये नमः, ॐ मदमर्दिन्यै नमः, ॐ विराट्रूपिण्यै नमः, ॐ स्वाहायै नमः, ॐ स्वधायै नमः, ॐ शुद्धायै नमः, ॐ निरूपास्तये नमः, ॐ सुभक्तिगायै नमः, ॐ निरूपिताद्वयायै नमः, ॐ विद्यायै नमः, ॐ नित्यानित्यस्वरूपिण्यै नमः, ॐ वैराजमार्गसञ्चारायै नमः, ॐ सर्वसत्पथदर्शिन्यै नमः, ॐ जालन्धर्यै नमः, ॐ मृडान्यै नमः, ॐ भवान्यै नमः, ॐ भवभञ्जिन्यै नमः, ॐ त्रैकालिकज्ञानतन्तवे नमः, ॐ त्रिकालज्ञानदायिन्यै नमः, ॐ नादातीतायै नमः, ॐ स्मृतये नमः, ॐ प्रज्ञायै नमः, ॐ धात्रीरूपायै नमः, ॐ त्रिपुष्करायै नमः, ॐ पराजितायै नमः, ॐ विधानज्ञायै नमः, ॐ विशेषितगुणात्मिकायै नमः, ॐ हिरण्यकेशिन्यै नमः, ॐ हेमायै नमः, ॐ ब्रह्मसूत्रविचक्षणायै नमः, ॐ असङ्ख्येयपदार्थान्त स्वरव्यञ्जनवैखर्यै नमः, ॐ मधुजिह्वायै नमः, ॐ मधुमत्यै नमः, ॐ मधुमासोदयायै नमः, ॐ मधवे नमः, ॐ माधव्यै नमः, ॐ महाभागायै नमः, ॐ मेघगम्भीरनिस्वनायै नमः, ॐ ब्रह्मविष्णुमहेशादिज्ञातव्यार्थविशेषगायै नमः, ॐ नाभौ वह्निशिखाकारायै नमः, ॐ ललाटे चन्द्रसन्निभायै नमः, ॐ भ्रूमध्ये भास्कराकारायै नमः, ॐ हृदि सर्वताराकृतये नमः, ॐ कृत्तिकादिभरण्यन्तनक्षत्रेश्चर्चितोदयायै नमः, ॐ ग्रहविद्यात्मिकायै नमः, ॐ ज्योतिषे नमः, ॐ ज्योतिर्विदे नमः, ॐ मतिजीविकायै नमः, ॐ ब्रह्माण्डगर्भिण्यै नमः, ॐ बालायै नमः। ॐ सप्तावर्णदेवतायै नमः। ॐ वैराजोत्तमसाम्राज्यायै नमः। ॐ कुमारकुशलोदयायै नमः। ॐ बगलायै नमः। ॐ भ्रमराम्बायै नमः। ॐ शिवद्यूत्यै नमः। ॐ शिवात्मिकायै नमः। ॐ मेरुविन्ध्यादिसंस्थानायै नमः। ॐ काश्मीरपुरवासिन्यै नमः। ॐ योगनिद्रायै नमः। ॐ महानिद्रायै नमः। ॐ विनिद्रायै नमः। ॐ राक्षसाश्रितायै नमः। ॐ सुवर्णदायै नमः। ॐ महागङ्गायै नमः। ॐ पञ्चख्यायै नमः। ॐ पञ्चसंहतये नमः। ॐ सुप्रजातायै नमः। ॐ सुवीर्यायै नमः। ॐ सुपोषायै नमः। ॐ सुपतये नमः। ॐ शिवायै नमः। ॐ सुगृहायै नमः। ॐ रक्तबीजान्तायै नमः। ॐ हतकन्दर्पजीविकायै नमः। ॐ समुद्रं व्योम मध्यस्थायै नमः। ॐ समबिन्दुसमाश्रयायै नमः। ॐ सौभाग्यरसजीवात्मने नमः। ॐ सारासारविवेकदृशे नमः। ॐ त्रिवल्यादि सुपुष्टाङ्गायै नमः। ॐ भारत्यै नमः। ॐ भरतश्रितायै नमः। ॐ नादब्रह्ममय्यै नमः। ॐ विद्यायै नमः। ॐ ज्ञानब्रह्ममय्यै नमः। ॐ परायै नमः। ॐ ब्रह्मनाडीनिरुक्तये नमः। ॐ ब्रह्मकैवल्यसाधनायै नमः। ॐ कालकेयमहोदारवीर्यविक्रमरूपिण्यै नमः। ॐ बडवाग्निशिखावक्त्रायै नमः। ॐ महाकबलायै नमः। ॐ तर्पणायै नमः। ॐ महाभूतायै नमः। ॐ महादर्पायै नमः। ॐ महासारायै नमः। ॐ महाक्रतवे नमः। ॐ पञ्चभूतायै नमः। ॐ महाग्रासायै नमः। ॐ पञ्चभूताधिदेवतायै नमः। ॐ सर्वप्रमाणायै नमः। ॐ सम्पत्तये नमः। ॐ सर्वरोगप्रतिक्रियायै नमः। ॐ ब्रह्माण्डान्तर्बहिर्व्याप्तायै नमः। ॐ विष्णुवक्षोविभूषणायै नमः। ॐ शाङ्कर्यै नमः। ॐ विधिवक्त्रस्थायै नमः। ॐ प्रवरायै नमः। ॐ वरहेतुक्यै नमः। ॐ हेममालायै नमः। ॐ शिखामालायै नमः। ॐ त्रिशिखायै नमः। ॐ पञ्चलोचनायै नमः। ॐ सर्वागमसदाचारमर्यादायै नमः। ॐ यातुभञ्जन्यै नमः। ॐ पुण्यश्लोकप्रबन्धाढ्यायै नमः। ॐ सर्वान्तर्यामिरूपिण्यै नमः। ॐ सामगानसमाराध्यायै नमः। ॐ श्रोतृकर्णरसायनायै नमः। ॐ जीवलोकैकजीवातवे नमः। ॐ भद्रोदारविलोकनायै नमः। ॐ तटित्कोटिलसत्कान्त्यै नमः। ॐ तरुण्यै नमः। ॐ हरिसुन्दर्यै नमः। ॐ मीननेत्रायै नमः। ॐ इन्द्राक्ष्यै नमः। ॐ विशालाक्ष्यै नमः। ॐ सुमङ्गलायै नमः। ॐ सर्वमङ्गलसम्पन्नायै नमः। ॐ साक्षान्मङ्गलदेवतायै नमः। ॐ देहहृद्दीपिकायै नमः। ॐ दीप्तये नमः। ॐ अर्धचन्द्रोल्लसद्दंष्ट्रायै नमः। ॐ यज्ञवाटिविलासिन्यै नमः। ॐ महादुर्गायै नमः। ॐ महोत्साहायै नमः। ॐ महादेवबलोदयायै नमः। ॐ डाकिनीड्यायै नमः। ॐ शाकिनीड्यायै नमः। ॐ साकिनीड्यायै नमः। ॐ समस्तजुषे नमः। ॐ निरङ्कुशायै नमः। ॐ नाकिवन्द्यायै नमः। ॐ षडाधाराधिदेवतायै नमः। ॐ भुवनज्ञाननिःश्रेणये नमः। ॐ भुवनाकारवल्लर्यै नमः। ॐ शाश्वत्यै नमः। ॐ शाश्वताकारायै नमः। ॐ लोकानुग्रहकारिण्यै नमः। ॐ सारस्यै नमः। ॐ मानस्यै नमः। ॐ हंस्यै नमः। ॐ हंसलोकप्रदायिन्यै नमः। ॐ चिन्मुद्रालङ्कृतकरायै नमः। ॐ कोटिसूर्यसमप्रभायै नमः। ॐ सुखप्राणिशिरोरेखायै नमः। ॐ सददृष्टप्रदायिन्यै नमः। ॐ सर्वसाङ्कर्यदोषघ्नै नमः। ॐ ग्रहोपद्रवनाशिन्यै नमः। ॐ क्षुद्रजन्तुभयघ्नै नमः। ॐ विषरोगादिभञ्जन्यै नमः। ॐ सदा शान्तायै नमः। ॐ सदा शुद्धायै नमः। ॐ गृहच्छिद्रनिवारिण्यै नमः। ॐ कलिदोषप्रशमन्यै नमः। ॐ कोलाहलपुरस्थितायै नमः। ॐ गौर्यै नमः। ॐ लाक्षणिक्यै नमः। ॐ मुख्यायै नमः। ॐ जघन्याकृतिवर्जितायै नमः। ॐ मायायै नमः। ॐ अविद्यायै नमः। ॐ मूलभूतायै नमः। ॐ वासव्यै नमः। ॐ विष्णुचेतनायै नमः। ॐ वादिन्यै नमः। ॐ वसुरूपायै नमः। ॐ वसुरत्नपरिच्छदायै नमः। ॐ छान्दस्यै नमः। ॐ चन्द्रहृदयायै नमः। ॐ मन्त्रस्वच्छन्दभैरव्यै नमः। ॐ वनमालायै नमः। ॐ वैजयन्त्यै नमः। ॐ पञ्चदिव्यायुधात्मिकायै नमः। ॐ पीताम्बरमय्यै नमः। ॐ चञ्चत्कौस्तुभायै नमः। ॐ हरिकामिन्यै नमः। ॐ नित्यायै नमः। ॐ तथ्यायै नमः। ॐ रमायै नमः। ॐ रामायै नमः। ॐ रमण्यै नमः। ॐ मृत्युभञ्जन्यै नमः। ॐ ज्येष्ठायै नमः। ॐ काष्ठायै नमः। ॐ धनिष्ठान्तायै नमः। ॐ शराङ्ग्यै नमः। ॐ निर्गुणप्रियायै नमः। ॐ मैत्रेयायै नमः। ॐ मित्रविन्दायै नमः। ॐ शेष्यशेषकलाशयायै नमः। ॐ वाराणसीवासलभ्यायै नमः। ॐ आर्यावर्तजनस्तुतायै नमः। ॐ जगदुत्पत्तिसंस्थानसंहारत्रयकारणायै नमः। ॐ अम्बायै नमः। ॐ विष्णुसर्वस्वायै नमः। ॐ महेश्वर्यै नमः। ॐ सर्वलोकानां जनन्यै नमः। ॐ पुण्यमूर्तये नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ सद्योजातादिपञ्चाग्निरूपायै नमः। ॐ पञ्चकपञ्चकायै नमः। ॐ यन्त्रलक्ष्म्यै नमः। ॐ भवत्यै नमः। ॐ आदये नमः। ॐ आद्याद्यायै नमः। ॐ सृष्ट्यादिकारणाकारविततये नमः। ॐ दोषवर्जितायै नमः। ॐ जगल्लक्ष्म्यै नमः। ॐ जगन्मात्रे नमः। ॐ विष्णुपत्यै नमः। ॐ नवकोटिमहाशक्तिसमुपास्य पदाम्बुजायै नमः। ॐ कनत्सौवर्णरत्नाढ्यै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ अनन्तनित्यमहिष्यै नमः। ॐ प्रपञ्चेश्वरनायक्यै नमः। ॐ अत्युच्छ्रितपदान्तस्थायै नमः। ॐ परमं व्योमनायक्यै नमः। ॐ नाकपृष्ठगताराध्यायै नमः। ॐ विष्णुलोकविलासिन्यै नमः। ॐ वैकुण्ठराजमहिष्यै नमः। ॐ श्रीरङ्गनगराश्रितायै नमः। ॐ रङ्गनायक्यै नमः। ॐ भूपुत्र्यै नमः। ॐ कृष्णायै नमः। ॐ वरदवल्लभायै नमः। ॐ कोटिब्रह्माण्डसंसेव्यायै नमः। ॐ कोटिरुद्रादिकीर्तितायै नमः। ॐ मातुलङ्गमयं खेटं बिभ्रत्यै नमः। ॐ सौवर्णचषकं बिभ्रत्यै नमः। ॐ पद्मद्वये दधानायै नमः। ॐ पूर्णकुम्भं बिभ्रत्यै नमः। ॐ कीरं दधानायै नमः। ॐ वरदाभये दधानायै नमः। ॐ पाशं बिभ्रत्यै नमः। ॐ अङ्कुशं बिभ्रत्यै नमः। ॐ शङ्खं वहन्त्यै नमः। ॐ चक्रं वहन्त्यै नमः। ॐ शूलं वहन्त्यै नमः। ॐ कृपाणिकां वहन्त्यै नमः। ॐ धनुर्बाणं बिभ्रत्यै नमः। ॐ अक्षमालां दधानायै नमः। ॐ चिन्मुद्रां बिभ्रत्यै नमः। ॐ अष्टादशभुजायै नमः। ॐ महाष्टादशपीठगायै नमः। ॐ लक्ष्म्यै नमः। ॐ भूमिनीलादिसंसेव्यायै नमः। ॐ स्वामिचित्तानुवर्तिन्यै नमः। ॐ पद्मायै नमः। ॐ पद्मालयायै नमः। ॐ पद्म्यै नमः। ॐ पूर्णकुम्भाभिषेचितायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दिराभाक्ष्ये नमः। ॐ क्षीरसागरकन्यकायै नमः। ॐ भार्गव्यै नमः। ॐ स्वतन्त्रेच्छायै नमः। ॐ वशीकृतजगत्पतये नमः। ॐ मङ्गलानां मङ्गलायै नमः। ॐ देवतानां देवतायै नमः। ॐ उत्तमानां उत्तमायै नमः। ॐ श्रेयसे नमः। ॐ परमामृतायै नमः। ॐ धनधान्याभिवृद्धये नमः। ॐ सार्वभौमसुखोच्छ्रयायै नमः। ॐ आन्दोलिकादिसौभाग्यायै नमः। ॐ मत्येभादिमहोदयायै नमः। ॐ पुत्रपौत्राभिवृद्धये नमः। ॐ विद्याभोगबलादिकायै नमः। ॐ आयुरारोग्यसम्पत्तये नमः। ॐ अष्टैश्वर्यायै नमः। ॐ परमेशविभूतये नमः। ॐ सूक्ष्मात् सूक्ष्मतनागतये नमः। ॐ सदयापाङ्गसंदत्तब्रह्मेन्द्रादिपदस्थितये नमः। ॐ अव्याहतमहाभाग्यायै नमः। ॐ अक्षोभ्यविक्रमायै नमः। ॐ वेदानां समन्वयायै नमः। ॐ वेदानाम् अविरोधाय नमः। ॐ निःश्रेयस पदप्राप्तिसाधनायै नमः। ॐ निःश्रेयस पदप्राप्तिफलायै नमः। ॐ श्रीमन्तराजराज्ञै नमः। ॐ श्रीविद्यायै नमः। ॐ क्षेमकारिण्यै नमः। ॐ श्रीबीजजपसन्तुष्टायै नमः। ॐ ऐं ह्रीं श्रीं बीजपालिकायै नमः। ॐ प्रपत्तिमार्गसुलभायै नमः। ॐ विष्णुप्रथमकिङ्कर्यै नमः। ॐ क्लींकारार्थसवित्र्यै नमः। ॐ सौमङ्गल्याधिदेवतायै नमः। ॐ श्रीषोडशाक्षरी विद्यायै नमः। ॐ श्रीयन्त्रपुरवासिन्यै नमः। ॐ सर्वमङ्गलमाङ्गल्यायै नमः। ॐ शिवायै नमः। ॐ सर्वार्थसाधिकायै नमः। ॐ शरण्यायै नमः। ॐ त्र्यम्बकायै नमः। ॐ देव्यै नमः। ॐ नारायण्यै नमः। इति श्रीलक्ष्मीसहस्रनामावलिः।